जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहं ता मारुतात्मजः नरावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीन्द्रस्य रामस्याक्लिष्टकर्मणः ृसैन्यानां निहंतामारुतात्मजः नरावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्चासहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्चासहस्रशः अर्धयित्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्धो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीं रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्चासहस्रशः अर्धयुत्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिशतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीं द्रश्या रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्चासहस्रशः अर्धयुक्त्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीं रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहंतामारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः सहस्रशः अर्धयित्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीं रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहंतामारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्चासहस्रशः अर्धयित्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीं रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्चासहस्रशः अर्धयित्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीं रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहंता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्चासहस्रशः अर्धयुत्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीं रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्चासहस्रशः अर्धयुत्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां जयत्यदि बलो रामो लक्ष्मणश्च महाबलः राजा जयतु सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलीं रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहंतामारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः सहस्रशः अर्धयित्वा पुरीं लङ्का मभिवाद्य च मैथिलीं संवृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसाम्